दशकं 93 चतुर्विंशतिः गुरवः। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासम् नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरः तज्जनेर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयि न्यस्तचेताः तापोच्चित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुः लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिः न हि चलति ततः सक्षमां शिक्षयेयम् गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च स्वच्छः स्यां पावनोऽहं मधुर उदकवद् वह्निवन्मास्म गृह्णां सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयाम् पुष्टिर्नष्टिः कलानां शशिन इव तनोः नात्मनोऽस्तीति विद्याम् तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहात् व्याधात्तपुत्रप्रणयमृत कपोतायितो मास्म भुवम् प्राप्तं प्राश्नन् सहेय क्षुधमपि शयुवत् सिन्धुवत्स्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वद् धनचयनवशात् माहमीश प्रणेशम् मा बध्यासं तरुण्या गजैव वशया नार्जयेयं धनौघम् हर्तान्यस्तं हि माध्वीहरैव मृगवत् मामुहं ग्राम्यगीतैः नात्या सज्जेय भोज्ये झषैव बलिषे पिङ्गलावन्निराशः सुप्यां भर्तव्ययोगात् कुररैव विभो सामिषोऽन्यैर्न हन्यै वर्तेयत्यक्तमानः सुखमतिशिशुवत् निस्सहायश्चरेयम् कन्याया एकशेषो वलयैव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्माभृधायानघोषं गेहेष्वन्यप्रणीतेषु अहिरिव निवसान्युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं
क्षपयसि जगदित्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात्। विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तनु बहुरुजा पीडितोऽयं विशेषात्। हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोः गेहे वित्ते कलत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति। सोऽयं वह्निशुनो वा परमिह परतः साम्प्रतं चाक्षिकर्ण त्वग्जिह्वाद्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे। दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष। नूनं नानाभवान्ते समधिगतममुं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्तमामा क्षिपविषयरसे पाहि मां मारुतेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।